मन्त्रपुष्पम्। ॐ धाता परस्ताद्यमुदा जहारा शक्रप्रविद्वान् प्रतस्य तस्रः तमेवम् विद्वानमृतैह भवति नान्यः पन्था अयनाय विद्यते। सहस्रशीर्षन्देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वन्नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान् नित्यम् विश्वन्नारायणगुम् हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवते पतिम् विश्वस्यात्मेश्वरगुम् शाश्वतगुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्मतत्त्वम् नारायणः परः नारायणपरो ध्याता ध्यानम् नारायणः परः। यश्च किञ्चिज्जगत्सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः। अनन्तमव्ययम् कविगुम् समुद्रेन्तम् विश्वशम्भुवम् पद्मकोशप्रतीकाशगुम् हृदयम् चाप्यथोमुखम् अथो निष्ट्यापि तस्यान्तेनाभ्यामुपतिष्ठते ज्वालमालाकुलम् भाते विश्वस्यायतनम् महत् सन्ततकम् शिलाभिस्तलम् वत्याकोशसन्निभम् तस्यान्तेषु सरगम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाच्यर्विश्वतोमुखः स्वाग्रभुज्युवजन् तिष्ठन्नाहारमजरः कविः त्रियगोधमदस्यायीरस्मयस्तस्य सन्तता सन्तापयति स्वम् देहमापादनमस्तकः तस्य मध्ये वह्निशिखा अणीयोर्दा व्यवस्थितः नीलतोयतमध्यस्तादुज्ज्वल्लेके भास्वरा नीवारशोकवत्तन्वी पीता वा स्वच्छणोपमा तस्या शिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म स शिवः स हरिश्चेन्द्रस्वाक्षर परमस्वराट्। यो वाम् पुष्पम् वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवते। एवम् वेद योपामायतनम् वेद आयतनवान् भवते। अग्निर्वा अपामायतनम् आयतनवान् भवते। योऽग्नेरायतनम् वेद आयतनवान् भवते। आपो वा अग्नेरायतनम् आयतनवान् भवते। य एवम् वेद योपामायतनम् वेद आयतनवान् भवते। वायुर्वा अपामायतनम् आयतनवान् भवते। यो वायोरायतनम् वेद आयतनवान् भवते। आपो वै वायोरायतनम् आयतनवान् भवते। एवम् वेद योपामायतनम् वेद आयतनवान् भवते। असं वै तपन्नपामायतनम् आयतनवान् भवते। यो मुष्यतवत आयतनम् वेद आयतनवान् भवते। आपो वा अमुष्यतवत आयतनम् आयतनवान् भवते। एवम् वेद योपामायतनम् वेद आयतनवान् भवते। चन्द्रमा वा अपामायतनम् आयतनवान् भवते। यश्चन्द्रमस आयतनम् वेद आयतनवान् भवते। आपो वै चन्द्रमस आयतनम् आयतनवान् भवते। एवम् वेद योपामायतनम् वेद आयतनवान् भवते। नक्षत्राणि वा अपामायतनम् आयतनवान् भवते। यो नक्षत्राणामायतनम् वेद आयतनवान् भवते। आपो वै नक्षत्राणामायतनम् आयतनवान् भवते। एवम् वेद योपामायतनम् वेद आयतनवान् भवते। पर्जन्यो वा अपामायतनम् आयतनवान् भवते। यः पर्जन्यस्यायतनम् वेद। आयतनवान् भवति। आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति। एवं वेद योऽपामायतनम् वेद आयतनवान् भवति। संवत्सरो वा अपामायतनम् आयतनवान् भवति। यः संवत्सरस्यायतनम् वेद आयतनवान् भवति। आपो वै संवत्सरस्यायतनम् आयतनवान् भवति। एवं वेद योऽप्सुनाभम् प्रतिष्ठिताम् वेद प्रत्येव तिष्ठति। किम् तद्विष्णोर्बलमाहुः कादिप्तिक्यम् परायणम् एको यद्धारयद्देवः रेजते रोदसे मुभे पाताद्विष्णोर्बलमाहुः अक्षराब्दित्युच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् आतनुष्व प्रतनुष्व बुद्धमाधमसन्धम आदित्ये चन्द्रवर्णानाम् गर्भमादेह्यः पुमानो यतस्य कगम् सूर्यगतम् चन्द्रमसेर्सङ्क्रुधे वारादम् जनयाग्रेऽग्निम् एकोर्ध्रमुच्यते राजाधिराजाय प्रसंह्य साहिने नमो वयम् वै श्रवणाय कुर्महे समे कामाङ्कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः। अन्तःशरदिभूतेषु गुहायाम् विश्वमूर्तिषु त्वम् यज्ञस्त्वम् वषट्कारस्त्वमिन्द्रस्त्वम् रुद्रस्त्वम् विष्णुस्त्वम् ब्रह्म त्वम् प्रजापतिः त्वम् तदापः पोज्योतिरसोऽमृतम् ब्रह्म भूर्भुवत्सुवरोम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। तदगम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। हरिः ओम्।